पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्
पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्
पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्
पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्। पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्।
पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्
पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं त्वं केतुः प्रणमाम्यहम् अश्वध्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात्